अन्ये तु वर्णयन्ति द्विविधं हि शरीरं स्थूलं सूक्ष्मं च। स्थूलं यदिदम् उपलभ्यते तदेव स्थूलशरीरं। सूक्ष्मं यदुत्तरत्र वक्ष्यते। सूक्ष्मशरीरविषये एकम् अधिकरणमेव अस्ति, तदन्तरप्रतिपत्तौ रंहति सम्परिष्वक्तः प्रश्ननिरूपणाभ्याम् इति। तत्र लोकान्तरं गच्छन् पुरुषः आत्मा जीवात्मा यदा गच्छति तदानीम् आत्मा तु स्वयं न गच्छति, अतः तत्र सूक्ष्मशरीरम् एवं सूक्ष्मशरीरविषये तत्र उक्तं। लोकान्तरगतिनिरूपणसन्दर्भे सूक्ष्मशरीरविषये वक्ष्यते। तच्च उभयमपि शरीरम् उभयमपि शरीरमेव अविशेषात् पूर्वत्र रथत्वेन संकीर्तितम्। आत्मानं रथिनं विद्धि इत्यत्र तदुभयविधमपि शरीरं संकीर्तितम्। इह तु सूक्ष्मम् अव्यक्तशब्देन परिगृह्यते। अत्र आत्मानं रथिनं विद्धि इत्यत्र स्थूलशरीरं सूक्ष्मशरीरम् उभयं गृहीतं, तन्मध्ये सूक्ष्मशरीरं यदस्ति तदत्र अव्यक्तशब्देन उत्तरत्र सन्दर्भे उच्यते इति स्वीकुर्मः। तर्हि अव्यक्तपदस्य स्वारस्यं भवति, सूत्रस्यापि स्वारस्यं भवति इति। सूक्ष्मं तु तदर्हत्वात् इति सूत्रं स्वारस्यं भवति तत्र इति वृत्तिकाराः वर्णयन्ति। तच्च उभयमपि शरीरम् अविशेषात् पूर्वत्र रथत्वेन संकीर्तितम्। इह तु न सूक्ष्मं तु तद् सूत्रम् अत्रैव अस्ति, पूर्वसूत्रं ततः पूर्वम् अस्ति खलु, तस्य अर्थः तदधीनत्वाच्च बन्धम् तदधीनत्वाद् अर्थवत् इत्यस्य कथं व्याख्यानं तर्हि इति चेत् तदुच्यते। तदधीनत्वाच्च बन्धमोक्षव्यवहारस्य तदधीनत्वाद् इत्यस्य तत्र परत्वं कथम् इत्यस्य उत्तरं वक्तुं तदधीनत्वाद् इति आगतम् इति। जीवात् तस्य परत्वं वक्तव्यं, कस्य अव्यक्तस्य। अव्यक्तपदार्थः इदानीं सूक्ष्मशरीरम् इति भवता उच्यते। तर्हि महतः परम् अव्यक्तम् अव्यक्तत्वेन रूपेण तदधीन नाम शरीरस्य तदपेक्षया सूक्ष्मत्वमस्ति इति अस्माभिः प्रतिपादितं पूर्वव्याख्याने। एवम् इदानीं तथा वक्तव्यमिति नास्ति, साक्षादेव वक्तुं किमस्ति। इन्द्रियेभ्यः पराह्यर्थाः अर्थेभ्यश्च परं मनः, मनसस्तु परा बुद्धिः, बुद्धेरात्मा महान् परः। अत्र आत्मशब्देन जीवात्मा गृह्यते इति स्वीकर्तव्यं। पक्षद्वयम् उक्तं, रीतिद्वयम् उक्तं। तत्र जीवात्मा गृह्यते इति पक्षः वृत्तिकारैः स्वीकृतः। तथा च महतः परम् अव्यक्तम् इत्यत्र जीवात्मनः अपेक्षया अव्यक्तपदार्थस्य परत्वं वक्तव्यं। महतः इत्युक्ते जीवात्मनः सकाशात् इत्यर्थो लभ्यते। महतः परम् अव्यक्तम् इत्युक्ते अव्यक्तशब्दस्य अर्थः सूक्ष्मशरीरम् इति। तर्हि किम् आयातं, सूक्ष्मशरीरस्य जीवापेक्षया परत्वं वक्तव्यम्, उत्कृष्टत्वं वक्तव्यं। तत् कथं वक्तुं शक्यते इति शङ्कायाः उत्तरं तदधीनत्वात् इत्यनेन सूत्रेण उच्यते इति वृत्तिकाराणां व्याख्यानं। सम्यक् वर्तते। तदधीनत्वात् इत्यस्य अर्थः कः? बन्धमोक्ष व्यवहारस्य जीवात्मनः बन्धः मोक्षः इति द्वयम्। एतद्द्वयमपि सूक्ष्मशरीराधीनं। सूक्ष्मशरीरसत्त्वे तस्य बन्धः, तद्विनाशे भिद्यते हृदयग्रन्थिः इति सूक्ष्मशरीरविनाशे मोक्षः। इत्येवं जीवस्य बन्धव्यवहारः मोक्षव्यवहारः एतद्द्वयमपि तदधीननिरूपणं, किं सूक्ष्मशरीराधीननिरूपणम् इति कृत्वा अनेन अभिप्रायेण सूक्ष्मशरीरं जीवापेक्षया परम् इत्यपि योजयितुं शक्यते इति तदधीनत्वात् इत्यस्य व्याख्यानम्। मायाधीनत्वम् इति अर्थो नास्ति इदानीम्। एवं न वक्तव्यमिति। एवं सूत्रार्थोपि सम्यक् सङ्गच्छते इति तेषाम् अभिप्रायः अस्ति। तदधीनत्वाच्च बन्धमोक्षव्यवहारस्य जीवात् तस्य परत्वं, जीवात् तस्य सूक्ष्मशरीरस्य
अव्यक्तशब्दप्रतिपाद्यस्य सूक्ष्मशरीरस्य परत्वम् यथा अर्थाधीनत्वात् इन्द्रियव्यापारस्य इन्द्रियेभ्यः परत्वम् अर्थानाम् इति इदं किं ज्ञायते वा तदधीनत्वात् अर्थवत् इत्यस्य व्याख्यानम् अर्थवत् इदानीं अर्थवत् पूर्वं कथमासीत् भाष्यकारव्याख्याने अर्थवती हि सा कल्पना सा प्रयोजनवती मायायाः कल्पनम् अचेतनप्रधानं माया इति नोच्यते अचेतनप्रधानस्य स्वभावं परित्यज्य अन्यादृशस्वभावा माया स्वीकृता तत् किमर्थं स्वीकर्तव्यं कल्पनागौरवं खलु इति चेन्न तस्य कल्पनेन प्रयोजनमस्ति इति प्रयोजनपरतया अर्थशब्दं गृहीत्वा भाष्यकारैः व्याख्यानं कृतमस्ति अर्थवत्वम् अर्थयुक्तत्वं प्रयोजनयुक्तत्वम् इत्यर्थे इदानीं सादृश्यार्थेवति वृत्तिकारव्याख्याने अर्थसदृशम् इति अर्थवत् इत्युक्ते मतुं न वति प्रत्ययः सादृश्ये अर्थवत् यथा अर्थः यथा इति इत्यस्य अर्थकः अर्थः यथा इत्युक्ते इन्द्रियेभ्यः परा ह्यर्थाः इत्युक्तं खलु अर्थानाम् इन्द्रियापेक्षया परत्वं यथा वर्ण्यते तथा अत्रापि सूक्ष्मशरीरस्य जीवापेक्षया परत्वं वर्ण्यताम् एवं सूत्रार्थः यथा अर्थाधीनत्वात् इन्द्रियव्यापारस्य इन्द्रियेभ्यः परत्वम् इन्द्रियव्यापारस्तु अर्थम् उपजीव्य खलु भवति अर्थो नास्ति चेत् इन्द्रियाणां व्यापारो भवति वा इन्द्रियाणां व्यापारो नाम अर्थसन्निकर्षादिव्यापारः विषयं विना सन्निकर्षो भवति वा तर्हि इन्द्रियस्य व्यापारस्तु अर्थम् अपेक्षते इति कृत्वा अर्थस्य इन्द्रियापेक्षया परत्वं वक्तव्यं तद्वदेव अत्रापि जीवापेक्षया सूक्ष्मशरीरं परम् इत्येवं रीत्या वर्ण्यताम् इति अर्थवत् इति तस्यापि योजनं कर्तव्यम् इति सूत्रद्वयं वृत्तिकारेण एवं योजितमस्ति तैस्तु एतद् वक्तव्यं तेषां खण्डनं क्रियते इदानीं वृत्तिकाराणां मतं खण्ड्यते तैस्तु एतद् वक्तव्यं तैः प्रश्नस्य उत्तरं वक्तव्यमस्ति किम् अविशेषेण शरीरद्वयस्य पूर्वत्र रथत्वेन सङ्कीर्तितत्वात् समानयोः प्रकृतत्वपरिशिष्टत्वयोः कथं सूक्ष्ममेव शरीरम् इह गृह्यते न पुनः स्थूलमिति तत् वक्तव्यमस्ति यतः इन्द्रियेभ्यः पूर्वं रथरथिरूपककल्पनायां शरीरं रथमेव तु इत्यत्र शरीरशब्देन सूक्ष्मशरीरं स्थूलशरीरं द्वयमपि गृहीतम् इति भवतां व्याख्यानं तर्हि उत्तरत्रसन्दर्भे केवलं सूक्ष्मशरीरमेव परामृश्यते अव्यक्तशब्देन परिशिष्टेन अव्यक्तशब्देन शरीरं परामर्ष्टव्यम् इति निर्णीते पूर्वं शरीरशब्देन शरीरद्वयं गृहीतम् अत्र तु तयोर्मध्ये एकमेव परिगृह्यते परामृश्यते इत्यत्र किं नियामकं तत्र किञ्चित् न्यूनता भवति किल इति पृच्छति अविशेषेण शरीरद्वयस्य पूर्वत्र रथत्वेन सङ्कीर्तितत्वात् शरीरद्वयस्य स्थूलसूक्ष्मशरीरयोः समानयोः प्रकृतत्वपरिशिष्टत्वयोः तत्र प्रकृतत्वं समानं प्रकृतत्वम् इदानीं शरीरद्वयस्यापि प्रकृतत्वमस्ति परिशिष्टत्वं कस्य अव्यक्तपदं परिशिष्टं वर्तते अभिधेय अर्थ अलाभेन परिशिष्टं नाम स एव अर्थः परिशिष्टत्वं च वर्तते तर्हि कथं सूक्ष्ममेव शरीरम् इह गृह्यते अव्यक्तशब्देन न पुनः स्थूलमिति एवं किं नियामकं पश्यसि इति तदा सः उत्तरं वदति वृत्तिकारः भोः आम्नातस्य अर्थं प्रतिपत्तुं प्रभवामः न आम्नातं पर्यनियोक्तुम् इति एतत् शाबरभाष्यवचनम् आम् शाबरभाष्यवचनं तदेव शाबरभाष्यवाक्यमिदं ननु अतिक्रमिष्याम इमम् आम्नायम् इति अग्रिमवाक्यमस्ति एतदुपरि जिज्ञासाधिकरणे अथातो धर्मजिज्ञासा इत्यत्र विद्यमानं वाक्यमिदं परन्तु अत्र आम्नानं पर्यनियोक्तुम् इत्यस्ति तत्र आम्नातस्य अर्थं प्रतिपत्तुं प्रभवामः न आम्नानं पर्यनियोक्तुम् आम्नानं कथं उभयम् अर्थं समान एव आम्नानम् अस्तु आम्नानं पर्यनियोक्तुं न शक्नुमः
इति आशयकः आम्नातं च अव्यक्तपदं तत्र अव्यक्तपदम् आम्नातं नाम उक्तं वेदेन प्रयुक्तमस्ति अव्यक्तम् इति पदं प्रयुक्तं तस्य कः अर्थः इति अस्माभिः आलोचयितुं शक्यते अव्यक्तपदं सूक्ष्ममेव प्रतिपादयितुं शक्नोति अव्यक्तपदस्य प्रवृत्तिनिमित्तं पश्यामश्चेत् तत् सूक्ष्मशरीरस्यैव ग्राहकं भवितुमर्हति इति कृत्वा वयं तथा व्याख्यानं कुर्मः अव्यक्तपदं सूक्ष्ममेव प्रतिपादयितुं शक्नोति न इतरत् अव्यक्तत्वात् इतरत् व्यक्तत्वात् तस्य इतरत् स्थूलशरीरं व्यक्तं खलु अव्यक्तं नास्ति तस्मात् तन्न गृह्यते इदमेव नियामकम् इति चेत् न एकवाक्यताधीनत्वाद् अर्थप्रतिपत्तेः इति पश्यतु आम्नातस्य अर्थं प्रतिपत्तुमेव प्रभवामः आम्नातं पर्यनियोक्तुं न प्रभवामः सत्यम् अस्माभिः आम्नातस्य पर्यनियोगो न क्रियते न आम्नादात् किं प्रतिपत्तव्यमिति विचारयितुं शक्यते खलु आम्नादात् तदेव अव्यक्तपदात् तदेव प्रतिपद्यते चेत् ततः परं प्रतिपत्त्यनन्तरं तात्पर्यार्थे निर्णीते इदमेव प्रतिपद्यते इति निर्णीतं चेत् इतः परं प्रष्टुं न शक्यते परन्तु प्रतिपत्तेः पूर्वं प्रष्टुं शक्यते खलु तदेव प्रतिपत्तव्यं वा अन्यदेव प्रतिपत्तव्यं वा इति लोके सर्वत्र तथैव अनुभूयमानं कथं तिरस्कर्तुं शक्यते इति कश्चित् पृच्छति चेत् सत्यं परन्तु अनुभूयमानं किम् इति यदा यावता न निर्णीतं शुक्तौ रजतम् अनुभूयते तदपि अनुभव एव तावता परीक्षा न कर्तव्या वा परीक्षायां क्रियमाणायाम् अनुभवोपि कदाचित् दुष्टः स्यात् अन्यथा भविष्यति अतः किं प्रतिपद्यते इति यावत्पर्यन्तं न निर्णीतं तावत्पर्यन्तम् अस्माभिः तदुपरि प्रश्नादिकं कर्तुं शक्यते अयञ्च प्रश्नः न आम्नातस्य पर्यनियोगो न आम्नायस्य पर्यनियोगो वा आम्नातस्य पर्यनियोगो न आम्नातेन किमुक्तम् इति विचारः प्रचलति तस्यां दशायाम् इदानीं पूर्वोत्तरवाक्यसन्दर्भम् उभयं परीक्ष्य यदा प्रतिपत्तेः निष्कर्षः क्रियते तदा भवदुक्तं न्याय्यं न भवति इत्येव यतः अत्र पूर्वोत्तरवाक्यसन्दर्भयोः एकवाक्यता अस्ति तर्हि पूर्वं शरीरद्वयम् उपस्थापितम् इदानीम् एकमेव गृह्यते इत्यत्र किञ्चित् प्रयोजनं वक्तव्यम् अन्यथा न युज्यते अतः एकवाक्यताधीनत्वाद् अर्थप्रतिपत्तेः न हि इमे पूर्वोत्तरे आम्नाते एकवाक्यताम् अनापद्य कञ्चिदर्थं प्रतिपादयतः पूर्वोत्तरे आम्नाते पूर्वोत्तरभावेन आम्नातं मन्त्रद्वयं तयोः एकवाक्यतायां प्रतीयमानायां तत् परित्यज्य कमपि अर्थं न गृहीतुं शक्नुमः ततः एकवाक्यताम् अनापद्य आम् एवम् एकवाक्यताम् आपद्यैव कञ्चिदर्थं प्रतिपादयतः तत्र द्वौ मन्त्रौ एवम् एकवाक्यताम् अनापद्य एकवाक्यताम् अप्राप्य एकवाक्यताम् एवं द्वावपि सन्दर्भौ इति प्रकृतः न अप्रकृतप्रक्रियाप्रसङ्गात् न च आकाङ्क्षामन्तरेण एकवाक्यता प्रतिपत्तिरस्ति तर्हि किम् एकवाक्यता अवश्यं कल्पनीया एकवाक्यता कल्पनाय आकाङ्क्षा अपेक्षते सा एव आकाङ्क्षा अस्माभिः प्रतिपादिता शरीरशब्देन तत्र यद्गृहीतम् अत्र अव्यक्तशब्दं प्रतिपाद्यम् अपेक्षते शब्दः स्वस्य प्रतिपाद्यं किम् इति आकाङ्क्षमाणः तिष्ठति इयम् आकाङ्क्षा पूरणीया तर्हि तत्र अविशिष्टायां शरीरद्वयस्य ग्राह्यत्वाकाङ्क्षायां यदि शरीरद्वयं तत्र प्रतिपादितं तर्हि द्वयमपि ग्राह्यम् इत्येव आकाङ्क्षा कार्यं करोति इति इत्युक्ते शरीरद्वयं यदि शरीरशब्देन प्रतिपाद्यते तत्र तर्हि तस्यापि आकाङ्क्षा भवति उत्तरसन्दर्भे शरीरद्वयस्य प्रतिपादकशब्दः कः इत्याकाङ्क्षा प्रतिपादकशब्दाकाङ्क्षा पूर्वसन्दर्भात् भवति उत्तरसन्दर्भात् प्रतिपाद्य अर्थाकाङ्क्षा भवति एवं पूर्वसन्दर्भे विद्यमानस्य शरीरपदस्य आकाङ्क्षा भवति उत्तरसन्दर्भे मदर्थप्रतिपादकः कः शब्दः इति उत्तरसन्दर्भे मया प्रतिपादितस्य अर्थस्य प्रतिपादकशब्दः कः इति आकाङ्क्षा उत्तरसन्दर्भे अव्यक्तपदं वर्तते मया कः अर्थः प्रतिपादनीयः इति अव्यक्तपदस्य आकाङ्क्षा एवम् इति अव्यक्तपदस्य आकाङ्क्षा
एवं तत्र अविशिष्टायां शरीरद्वयस्य ग्राह्यत्वाकाङ्क्षायां शरीरद्वयस्य ग्राह्यत्वं वक्तव्यं केनचित् पदेन तदादृश आकाङ्क्षायां यथाकाङ्क्षं सम्बन्धे अनभ्युपगम्यमाने एकवाक्यतैव बाधिता भवति कुतः आम्नातस्य अर्थस्य प्रतिपत्तिः तर्हि आम्नातस्य अर्थस्य प्रतिपत्तिरेव न भवति तव एकवाक्यतां भन्त्वा तस्मात् एकवाक्यता प्रथमम् आलोचनीया तदानीं वृत्तिकारः किञ्चित् नियामकं वदति न चैवं मन्तव्यं दुश्शोधत्वात् सूक्ष्मस्यैव शरीरस्य इह ग्रहणं स्थूलस्य तु स्पष्टबीभत्सतया दृष्टबीभत्सतया सुशोधत्वात् अग्रहणम् इति पश्यतु नियामकं प्रदर्शयति वृत्तिकारः यद्यपि पूर्वस्मिन् सन्दर्भे शरीरद्वयम् उपस्थापितं तयोर्मध्ये उत्तरसन्दर्भे अव्यक्तपदेन सूक्ष्ममेव शरीरं गृह्यते इत्यत्र किञ्चित् नियामकमस्ति किं तद् नियामकम् इत्युक्ते सूक्ष्मशरीरव्यतिरिक्तत्वं खलु यत्नेन शोधनीयं वर्तते आत्मनः अत्र आत्मा किमर्थमयं सर्वोऽपि सन्दर्भः आत्मा शरीराद्यपेक्षया अतिरिक्तत्वेन असंसारित्वेन वर्णनीयः शरीरातिरिक्तत्वेन असंसारी आत्मतत्त्वं निर्णेतव्यमस्ति एतदर्थम् एवं परापरभावः कल्प्यते एतदपेक्षया इदं परम् इत्येवं रीत्या नाम विष्णोः परमं पदं किं रूपम् इति वक्तव्यम् आम् विष्णोः परमं पदम् एतादृशसर्वशरीराद्यपेक्षया अतिरिक्तम् असंसारी इत्येतत् प्रतिपादयितुम् अयं सन्दर्भः उपयोक्तव्यः अस्ति तर्हि पश्यन्तु स्थूलशरीरापेक्षया आत्मतत्त्वस्य वैलक्षण्यम् आत्मनः वैलक्षण्यं सुबोधं सुलभतया अवगन्तुं शक्यं सूक्ष्मशरीरं तु अहम् इति भासमानमस्ति अहम् इति भासमानपदार्थात् आत्मनः वैलक्षण्यं शुद्धस्य आत्मनः वैलक्षण्यं दुर्बोधं स्थूलशरीरापेक्षया आत्मा विलक्षणा इति नैयायिका अपि सुलभतया उपपादयन्ति तदुपपादने क्लेशः एव नास्ति परन्तु अहम् इति प्रतीयमानः यः पदार्थः सः चिदचित् ग्रन्थिः तत्र सूक्ष्मशरीरस्यापि प्रवेशो वर्तते तस्य सकाशात् आत्मा अन्यः इति प्रतिपादयितुम् इत्यस्य अर्थः कः सूक्ष्मशरीरात् आत्मनो वैलक्षण्यं प्रतिपादयितुम् इदानीं वेदान्तशास्त्रं विशिष्य उद्यतं वर्तते तत्रैव यत्नकार्यः इति अतः सूक्ष्मशरीरादेव वैलक्षण्यं यत्नेन प्रतिपादनीयम् इति कृत्वा सूक्ष्मशरीरमेव परिगृह्णाति उत्तरसन्दर्भे इति वक्तुं शक्यते इति अर्थः वृत्तिकाराणां पुनः प्रश्नः न चैवं मन्तव्यं सुशोधत्वात् सूक्ष्मस्यैव शरीरस्य इह ग्रहणं स्थूलस्य तु दृष्टबीभत्सता नाम हेयता बीभत्सत्वं बीभत्सः इत्युक्ते यस्मात् अस्माकं किं स्वयमेव तत्र जिहासा भवति यस्य दर्शनमात्रेणैव जुगुप्सा न जुगुप्सा इत्यर्थे जुगुप्सितं वर्तते तस्य अनेके परिणामाः इहैव दृश्यन्ते तत्र आत्मा तदपेक्षया विलक्षणः इति झटिति निर्णयितुं शक्यते इति दृष्टबीभत्सतया सुशोधत्वं नाम तदपेक्षया आत्मनो वैलक्षण्यस्य वेगेन उपपादयितुं शक्यत्वात् सुलभतया उपपादयितुं शक्यत्वात् अग्रहणम् इति पूर्वसन्दर्भे शरीरशब्देन किमर्थं स्थूलशरीरं स्वीक्रियते इति उच्यते वृत्तिकारे अत्रापि सूक्ष्ममेव शरीरं स्वीक्रियतां भेदनापि शक्तिरस्ति किमर्थं तथा उक्त्वा ततः परम् अत्र एकांशं परित्यज्य एकांशः एव स्वीक्रियते तत्तु तैरेव वक्तव्यं न पूर्वत्र सूक्ष्मशरीरस्य उपेक्षायां मानं नास्ति लोकसिद्धम् अनूद्यते खलु पूर्वपर्याये न किमस्ति पूर्वसन्दर्भे लोकप्रतीतिसिद्धं तथैव अनूद्यते लोके शरीरशब्देन स्थूलशरीरमपि प्रसिद्धमेव अस्ति तत् तथैव अनूद्यते उत्तरसन्दर्भस्तु शोधनाय परत्वमुच्यते प्रथमसन्दर्भे केवलं रूपककल्पना
गृहीत्वा मध्ये तद्विष्णोः परमं पदम् इत्युक्त्वा ततः परम् एतदागच्छति। आम् तर्हि उत्तरसन्दर्भस्तु शोधनार्थं तत्रैव प्रवृत्तिः इति कृत्वा तथा उक्तम् इति स्वीकर्तुं शक्यते। परन्तु सूक्ष्मशरीरान्तर्गतं मनः इन्द्रियाणि एतत् सर्वं यदस्ति तत् सर्वं पृथक् गृहीतं खलु। अत्रापि गृहीतं ततः गृहीतं पृथक् कुतः स्वीकर्तव्यम्? इदमपि वक्तुं शक्यते परन्तु इदानीं द्वयं स्वीकृतं वृत्तिकारैः सूक्ष्मं स्थूलं द्वयं स्वीकृतम् आत्मानं रथिनं विद्धि शरीरं रथमेव तु इत्यत्र द्वयं स्वीकृतं नाम तत्रापि न वक्तव्यमिति स्यात् तदपि सापि युक्तिः सम्यक् एव परन्तु तैः स्वीकृतमस्ति सूक्ष्मशरीरं पृथक् न वक्तव्यमिति सूक्ष्मशरीर अवयवाः गृहीताः प्राणो न गृहीतः अपेक्षते चेत् किञ्चित् सूक्ष्मशरीरत्वेन रूपेण एकवारं ग्रहणं तद् अवयवानाम् इन्द्रियत्वेन रूपेण किञ्चित् रूपभेदमादाय कथञ्चित् वक्तुं शक्यते अपेक्षते चेत् इन्द्रियत्वेन रूपेण किञ्चित् ग्रहणं प्राणानां ग्रहणं नास्ति एव तर्हि सूक्ष्मशरीरत्वेन एकं ग्रहणं कृतम् इति वा किमपि वक्तव्यं स्यात् अस्तु तेन तथा व्याख्यातम् इदानीं तत् निराक्रियते एवं न मन्तव्यम् इति यतः नैव इह शोधनं कस्यचित् विवक्ष्यते अत्र शोधकवाक्यं नास्ति इदम् इन्द्रियेभ्यः पराह्यर्थः अर्थेभ्यश्च परं मनः इति तु शोधकवाक्यं न इति न हि नैव इह शोधनं कस्यचित् विवक्ष्यते न ह्यत्र शोधनविधायि किञ्चित् आख्यातमस्ति शोधनं कर्तव्यम् इति आख्यातमस्ति वा आपाततः उक्तं परन्तु वृत्तिकारः किं मन्यते भोः शोधनं कर्तव्यम् इति उच्यते चेदेव शोधनं सिद्ध्यति इति नास्ति शुद्ध्यस्व एवं वक्तव्यमिति नास्ति इतः परत्वम् उक्तं खलु परत्वम् उत्कृष्टत्वम् अपरपर्यायम् उत्कृष्टत्वं च भेदं विना न सङ्गच्छते इति कृत्वा भेदोऽपि ज्ञायते इन्द्रियेभ्यः पराह्यर्थाः इत्युक्ते अर्थः इन्द्रियापेक्षया अन्यः इति ज्ञायते अर्थेभ्यश्च परं मनः अन्यत्वं ज्ञायते एवञ्च उत्कृष्टत्वप्रतिपादनेन अन्यत्वम् अर्थात् सूच्यते तदेव अन्यत्वप्रतिपादनम् अर्थात् लभ्यते यद् अन्यत्वं तदेव शोधनं नाम सर्वापेक्षया आत्मा अन्यः उत्कृष्टत्व अन्यथानुपत्या अन्यत्वं च लभ्यते इति कृत्वा आत्मनः इतरभेदस्तु अर्थात् लभ्यते तदेव शोधनं तर्हि शोधकवाक्यमेव इति वृत्तिकारस्य आशयः भवितुमर्हति वक्तव्यं तत्र यद्वक्तव्यं तदग्रे उच्यते यतो नैव इह शोधनं कस्यचित् विवक्ष्यते न ह्यत्र शोधनविधायि किञ्चित् आख्यातमस्ति अनन्तरनिर्दिष्टत्वात् तु किं तत् विष्णोः परमं पदम् इति इदमिह विवक्ष्यते तथा हि इदमस्मात् परम् इत्युक्त्वा पुरुषात् न परं किञ्चित् इत्याह सर्वथा अपि तु आनुमानिकनिराकरणोपपत्तेः तथा नाम अस्तु न किञ्चित् छिद्यते अन्ते अन्ततो गत्वा किं कृतं ज्ञायते वा भवतु नाम कृत्वा चिन्तया अङ्गीकृतमपि भवतु वृत्तिकाररीत्या तथैव स्वीक्रियतां सूक्ष्मशरीरं स्वीक्रियतां तैरुक्तरीत्या सर्वं वर्ण्यतां परन्तु अचेतनप्रधानं गृह्यते इति तु पक्षस्य खण्डनं न गृह्यते इति तु आगतमेव अस्तु तत् वृत्तिकाराणां व्याख्यानं यदि सम्यक् तव भाति तत् स्वीक्रियताम् इत्येव परन्तु तत् स्वमतं न वृत्तिकाररीत्या योजने ईषदनुपपत्तिस्तु भाष्यकाराणाम् अस्त्येव अनुपपत्तिः इयमेव पूर्वसन्दर्भे स्थूलशरीरं सूक्ष्मशरीरं च गृह्यते इति कथने क्लेशः वर्तते व्याख्याने यतः सूक्ष्मशरीरान्तर्गताः अनेन उक्तरीत्या केचन पदार्थाः पृथक् परिगणिताः तेषाम् इदानीं सूक्ष्मशरीरापेक्षया परत्वं वक्तव्यम् अत्रापि वक्तव्यं परापरभावः यदि अर्थात् अन्यत्वं गमयति इत्युक्तं खलु परत्वकथनेन अर्थात् अन्यत्वं गमयति इति अन्यत्वं गमयति इति स्वीकार्ये सत्यं गमयेदेव परन्तु अत्र सूक्ष्मशरीरस्य अव्यक्तपदेन ग्रहणं यदि स्यात् तर्हि सूक्ष्मशरीर अन्तर्गतानाम् इन्द्रियाणामपि तेन ग्रहणं जातमेव एवं खलु येषां ग्रहणं न जातं तेषां ग्रहणं जातं इत्येव उक्तव्यं प्राणादीनां
तथा न इन्द्रियापेक्षया न पश्यन्तु इन्द्रियेभ्यः पराह्यर्थाः इत्यस्ति एवमस्ति इन्द्रियाणां सूक्ष्मशरीरे अन्तर्भावः अस्ति वा न वा तर्हि सर्वं समाप्य महतः परम् अव्यक्तम् इति कथं सङ्गच्छते अव्यक्तशब्देन सूक्ष्मशरीरं गृह्यते चेत् शरीरे ये अनुक्ताः ते एव गृह्यन्ते इति इदं कथञ्चित् क्लिष्टं व्याख्यानं खलु तत् स्वारस्यं न भवति तदेव स्वारस्यभङ्गस्तु भवत्येव स्थूलशरीरग्रहणे स्थूलशरीरापेक्षया स्थूलशरीरस्यापि अव्यक्तत्वेन रूपेण ग्रहणे अन्ततो गत्वा किं भवति अव्यक्तम् उपस्थापितमित्येव भवति स्थूलशरीरस्य अव्यक्तत्वेन ग्रहणं नाम गुणत्वेन रूपेण गन्धवत्वम् इत्युच्यते खलु तद्वत् भविष्यति गुणत्वेन गन्धवत्वं नाम जलेपि अस्ति इति वद जातं व्यापकं जातं तत् तर्हि अव्यक्तत्वेन रूपेण ग्रहणम् इत्युक्ते अव्यक्तत्वेन रूपेण ग्रहणं नाम अव्यक्तत्वेन माया एव अव्यक्तत्वेन रूपेण तस्य परत्वं स्थूलशरीरत्वेन रूपेण पूर्वोक्तसन्दर्भ एकवाक्यता च स्थूलशरीरस्यैव ग्रहणमिति कृत्वा पूर्वसन्दर्भे उक्तस्य शरीरपदेन परामृष्टस्य ग्रहणं भवति तदा अव्यक्तत्वेन रूपेण उपस्थापनं मायात्वेन उपस्थापनम् इति कृत्वा परत्वं च उपपादयितुं शक्यते इति स्थिते एकया रीत्या भवत् व्याख्याने क्लिष्टता वर्तते इत्येव अतः अत्र किं सूक्ष्मशरीरस्य एव ग्रहणम् इति यदा उच्यते अव्यक्तपदेन सूक्ष्मशरीरान्तर्गतानाम् इन्द्रियाणामपि ग्रहणं जातमेव इति कृत्वा इन्द्रियेभ्यः पराह्यर्थाः इति पूर्वसन्दर्भे यदा अपि च शोधकवाक्यमिति इति च उच्यते भवता शोधकवाक्यं चेत् अन्यत्वं विवक्षितमिति ज्ञायते अन्यत्वविवक्षां कृत्वा यदि उच्यते तर्हि किञ्चित् इतस्ततः भविष्यति अन्यत्वं न विवक्षितम् इत्युक्ते क्लेशो न भवति वस्तुगत्या किं भवति आध्यानाय प्रयोजनाभावात् इत्येकम् अधिकरणम् अग्रे तृतीयाध्याये आगमिष्यति इममेव सन्दर्भमादाय तत्र अवान्तरपरापरभावः ध्यानार्थं विवक्षितो न वा इति विचार्य न विवक्षितः इति निर्णयः कृतः अत्र अवान्तरपरापरभावस्य ध्यानार्थं विवक्षा नास्ति उपासनप्रकरणमपि नास्ति ध्यानं नाम निधिध्यासनमित्येव विवक्षितं निधिध्यासनेपि अवान्तरपरापरभावस्य विवक्षा नास्ति इति एकः विचारः अस्ति तद् अस्तु तत्र पश्चात् पश्यामः एवञ्च एतत् सर्वं पर्यालोचयामश्चेत् अत्र तदादाय अत्र लिख्यते इदं न शोधकवाक्यम् इति सर्वथापि भवतु वृत्तिकारमतं स्वीक्रियते चेदपि अचेतनप्रधानस्य इह ग्रहणं नास्ति इति नः किञ्चित् छिद्यते नः अस्माकं किमपि न बाधकं नास्ति इति अग्रिमं सूत्रं ज्ञेयत्वावचनाच्च तद् योजयितुं शक्यते तद् अत्रापि सङ्गच्छते कुतः न मायाधीनत्वं वर्तते मायात्वेन रूपेण वर्तते अर्थवती हि सा कल्पना तत्रापि युज्यते तत्र अस्माकं भाष्यकारव्याख्यानेपि योजने कोऽपि क्लेशो नास्ति तद्रीत्यापि नास्ति तद्रीत्यापि सम्यगेव अस्ति अस्मद्रीत्यापि सम्यगेव अस्ति ज्ञेयत्वावचनाच्च ज्ञेयत्वेन च साङ्ख्यैः प्रधानं स्मर्यते अत्र इदमपि सूत्रम् अचेतनप्रधानस्य इह परिग्रहो नास्ति इति तद् निराकरणार्थमेव अशब्दत्वम् इत्येव न प्रायेण तन्निष्ठस्य मोक्षोपदेशात् हेयत्वावचनाच्च तन्निष्ठस्य मोक्षोपदेशात् इत्युक्तं खलु तन्निष्ठस्य मोक्षोपदेशात् इति यत्र या युक्तिरुक्ता तद्वदिदं सूत्रं ज्ञेयत्व अवचनाच्च अर्थं प्रथमतः वदामि यदि अत्र साङ्ख्यपरिकल्पितम् अचेतनप्रधानं स्वीकृतं स्यात् तर्हि तस्य ज्ञेयत्वं ब्रूयात् श्रुतिः कुतः साङ्ख्यमतरीत्या मुमुक्षुणा अचेतनप्रधानं ज्ञेयं भवति प्रतियोगिविधया यतः साङ्ख्यमतरीत्या भेदज्ञानं मोक्षस्य कारणम् अचेतनप्रधानापेक्षया पुरुषस्य वैलक्षण्यविषयकं यत् ज्ञानं तत् साक्षात् मोक्षकारणम् इत्यस्ति तर्हि साक्षात् मोक्षकारणीभूतज्ञानविषयत्वेन अत्र प्रतिपादनं नास्ति इति यदि
साङ्ख्यमतरीत्या अत्र अचेतनप्रधानं गृह्यते तर्हि तस्य साक्षात् मोक्षकारणीभूतज्ञानविषयत्वं तन्मते अस्ति। यदि तथा स्यात् तर्हि मुमुक्षुज्ञेयत्वं मुमुक्षुणा ज्ञेयत्वम् अत्र श्रुतिः वदेत् अचेतन अस्य अव्यक्तपदार्थस्य, परन्तु मुमुक्षुणा ज्ञेयत्वम् अत्र नोच्यते। अस्माकं रीत्या चेत् मायायाः मुमुक्षुज्ञेयत्वं नास्ति, माया ज्ञातव्या नास्ति इति न, परन्तु मोक्षकारणीभूतं ज्ञानं केवलचिन्मात्रज्ञानं, चिन्मात्रविषयक अखण्डाकारवृत्तिरेव। तत्र मायापि तत्र मोक्षकारणीभूतज्ञाने विषयीभवति इति नास्ति। मायापेक्षया वैलक्षण्यं ज्ञातव्यं वा इत्युक्ते ज्ञातव्यं, तत् प्रागेव ज्ञातव्यं, साक्षात् मोक्षकारणीभूतस्य ज्ञानस्य विषयो न नास्ति। यतः भेदज्ञानं मोक्षकारणं न, भेदज्ञानं चेत् प्रतियोगितया ज्ञातव्यं स्यात्। किम् अभेदज्ञानं नाम इदं तच्च अभिन्नम् एवं साकारज्ञानं सप्रकारकज्ञानं न, चिन्मात्रज्ञानमित्येव। अखण्डाकारवृत्तिर्न स्यात् तर्हि, नो चेत्। इदानीं भाष्यं पश्यामः। एवं तावदेव। ज्ञेयत्वेन च साङ्ख्यैः प्रधानं स्मर्यते गुणपुरुषान्तरज्ञानात् कैवल्यमिति वदद्भिः। गुणपुरुषान्तरज्ञानात्, गुणपुरुषयोरन्तरज्ञानात्। गुणः इत्यनेन त्रिगुणात्मकं प्रधानं। गुणः इत्युक्ते केवलं गुणः इति न, त्रिगुणात्मकं प्रधानम् इत्यर्थः। त्रिगुणात्मकप्रधानस्य पुरुषस्य च अन्तरज्ञानेन, अन्तरज्ञानं भेदज्ञानं, भेदज्ञानात् कैवल्यं जायते इति वदद्भिः साङ्ख्यैः ज्ञेयत्वेन प्रधानं स्मर्यते। न हि गुणस्वरूपम् अज्ञात्वा गुणेभ्यः पुरुषस्य अन्तरं ज्ञातुं शक्यं ज्ञातुम् इति नैव शक्यते। क्वचिच्च विभूतिविशेषप्राप्तये प्रधानं ज्ञेयम् इति स्मरन्ति, तदप्यस्ति। प्रधानस्य उपास्यत्वमपि तैः उच्यते। विभूतिविशेष प्रकृतिलयार्थं, विभूतिविशेषप्राप्त्यर्थं प्रकृतिलयार्थं योगशास्त्रं नाम एतेषां साङ्ख्यानामेव पद्धतिः इति कृत्वा विभूतिविशेषप्राप्तये तत्र ज्ञेयत्वम् उच्यते। न च इदम् इह अव्यक्तं ज्ञेयत्वेन उच्यते। अत्र ज्ञेयत्वेन वक्तव्यं। यदि अव्यक्तपदम् अत्र अचेतनप्रधानं स्यात् तर्हि तस्यापि ज्ञेयत्वं वर्तते इति कृत्वा ज्ञेयत्वेन श्रुत्या तस्य उपदेशः कर्तव्यः आसीत्। परन्तु ज्ञेयत्वेन उपदेशस्तु न क्रियते, अव्यक्तपदं वर्तते तावदेव। मुमुक्षुज्ञेयत्वेन अत्र एवं पृच्छति, श्रुत्या किञ्चित् अव्यक्तम् उपदिष्टं खलु। श्रुत्या अव्यक्तम् अव्यक्तपदार्थः अचेतनप्रधानमिति मन्यतां। तर्हि अव्यक्तपदार्थस्य ज्ञेयत्वम् अस्ति एव, साङ्ख्यः वदेत्। तत्र श्रुत्या उपदिष्टं चेत् तत् ज्ञेयम् इति अस्माभिः स्वयमेव ज्ञायते खलु। उपदेशं कृत्वा इदं त्वया ज्ञेयम् एवं वक्तव्यं वा? श्रुत्या स्वर्गकामो यजेत इत्युक्तं चेत् यागस्य स्वर्गसाधनत्वम् अस्माभिः ज्ञेयम् इति स्वयं ज्ञायते खलु। स्वर्गकामो यजेत इत्युक्त्वा यागस्य स्वर्गसाधनत्वं त्वया ज्ञेयम् इति विशिष्य वक्तव्यं वा? उपदिष्टं चेत् पर्याप्तं। श्रुत्या उक्तं चेत् ज्ञेयमेव, ज्ञेयत्वम् उक्तमेव। तत्र ज्ञेयत्ववचनं ज्ञेयत्व अवचनाच्च इति सूत्रम्। अत्र स्वारस्यं किमित्युक्ते अज्ञेयत्वात् इति नोक्तं, ज्ञेयत्ववचनाभावः हेतुः। अत्र अचेतनप्रधानं न ग्राह्यम् इत्यत्र ज्ञेयत्वाभावात् इति सूत्रम् अकृत्वा ज्ञेयत्ववचनाभावात् इति किमर्थम् उक्तं? ज्ञेयत्व अवचनात् इति खलु। तर्हि ज्ञेयत्वप्रतिपादकवचनशून्यत्वं हेतुः, अचेतनप्रधानं न ग्राह्यम् इत्यत्र ज्ञेयत्वाभावः इति न। मोक्षकारणीभूतं यज्ञानं तद्विषयीभूतत्वं श्रुत्या न कीर्त्यते इत्युक्ते साङ्ख्योऽपि वदेत्, उपरि परिष्कृत्य वदेत्, भोः अस्माकं रीत्यापि पुरुषज्ञानादेव मोक्षः, पुरुषज्ञानादेव मोक्षः। तत्र अचेतनप्रधानस्य तु
मोक्षकारणीभूतज्ञानविषयत्वम् अस्ति वा इत्युक्ते प्रतियोगिविधया भासते इति कृत्वा भवता उच्यते परन्तु तदपेक्षया पुरुषः खलु ज्ञातव्यः तस्मात् ज्ञेयत्वं किं वक्तव्यं तेन किञ्चित् तेन परिष्कर्तव्यमस्ति अस्माकं रीत्यापि ज्ञेयत्वं नास्ति इति वक्तुं न शक्यते ज्ञेयत्वम् अस्ति तस्य परन्तु मुमुक्षुकारणीभूतज्ञानविषयत्वेन ज्ञेयत्वम् उक्तं वा इदं तत्र विवक्षितं तदेव ज्ञेयत्व अवचनादिति अवचनपर्यन्तं सूत्रकरणेन किं विवक्षितम् इत्युक्ते मुमुक्षुणा ज्ञेयत्वं मोक्षकारणीभूतज्ञानविषयत्वेन प्रतिपादनम् अत्र अस्ति वा इत्युक्ते नास्ति इत्येव त्वया तद् निराकर्तुं न शक्यते प्रतियोगिविधया प्रविष्टं चेदपि ज्ञेयं भवत्येव भेदज्ञानं मोक्षकारणम् इति वदद्भिः अचेतनप्रधानस्य ज्ञेयत्वं वक्तव्यमेव अस्तु न हि गुणस्वरूपम् अज्ञात्वा गुणेभ्यः पुरुषस्य अन्तरं शक्यं ज्ञातुमिति क्वचिच्च विभूतिविशेषप्राप्तये प्रधानं ज्ञेयमिति स्मरन्ति न च इदम् इह अव्यक्तं ज्ञेयत्वेन उच्यते पदमात्रं ह्य अव्यक्तशब्दः न इह अव्यक्तं ज्ञातव्यम् उपासितव्यं च इति वाक्यमस्ति तत्र अन्ततो गत्वा अव्यक्तम् उक्त्वा श्रुतिः अग्रे गच्छति महतः परम् अव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः सः ज्ञेयः इत्येव अग्रे अग्रिमसन्दर्भेणापि पुरुषस्वरूपमेव ज्ञातव्यं तद्विष्णोः परमं पदम् अग्रे किमस्ति सोऽध्वनः परमाप्नोति तद्विष्णोः परमं पदं पुरुषान्नगरपरं किञ्चित् तस्यैव ज्ञेयत्वम् उक्तम् इति अन्ततो गत्वा अग्रे वाक्यानि पश्यन्तु तत्र पदमात्रं अव्यक्तशब्दः इत्यस्य पदमात् अव्यक्तमिति पदमस्ति तावदेव अव्यक्तमिति पदस्य अर्थः भवता मोक्षाय चिन्तनीयः इति नोक्तम् अव्यक्तमिति पदं वर्तते तावता झटिति भवता अचेतनप्रधानम् अत्र उच्यते इति आनीयते चेत् अचेतनप्रधानस्य यः स्वभावः सः अत्र प्रतिभिज्ञायते वा इति द्रष्टव्यम् अव्यक्तपदं प्रतिभिज्ञायते अव्यक्तपदार्थः यदि अचेतनप्रधानं स्यात् तर्हि अचेतनप्रधानस्य यत् स्वरूपं भवन्मते अस्ति तदत्र प्रतिभिज्ञायते इत्यपि वक्तव्यं तच्च कीदृशं स्वरूपम् इत्युक्ते मोक्षकारणीभूतज्ञानविषयत्वं तस्य स्वभावः भवता उच्यते मोक्षाय ज्ञातव्यत्वं तस्य अस्ति तदत्र उच्यते वा नोच्यते मोक्षाय ज्ञातव्यत्वेन प्रतिपादनमस्ति वा नास्ति मोक्षाय ज्ञातव्यत्वं पुरुषस्यैव उच्यते अस्मिन् कठोपनिषत् सन्दर्भे न तु अचेतनप्रधानस्य न तु अव्यक्तपदार्थस्य तस्मात् तदत्र न गृह्यते इति अर्थः न च अनुपदिष्टं पदार्थज्ञानं पुरुषार्थम् इति शक्यं प्रतिपत्तुं अनुपदिष्टं पदार्थज्ञानं यदि मोक्षाय ज्ञातव्यमिति नोच्यते तर्हि तत् मोक्षाय ज्ञातव्यमिति अस्माभिः प्रतिपत्तुं न शक्यते तस्मात् मोक्षाय अज्ञातव्य एव कश्चित् पदार्थः अव्यक्तशब्देन ग्राह्यः इति वक्तव्यं तत् कदा सङ्गच्छते अस्मदुक्तरीत्या मायायाः ग्रहणे सङ्गच्छते माया तु मोक्षकारणीभूतज्ञानस्य विषयो न अज्ञानतत्कार्य अविषयक आत्ममात्रविषयकज्ञानं मोक्षकारणम् इति कार्यकारणभावः निर्णीतो वर्तते अन्यथा अहमज्ञः इति ज्ञानेनापि मोक्षः स्यात् तन्नेष्यते न च यतः किं भवति अस्माकं रीत्या सर्वस्मिन्नपि ज्ञाने आत्माविषयः सत्पदार्थः सद्रूपेण भासते ब्रह्म आत्मतत्त्वं नाम आत्मतत्त्वमेव स्वप्रकाशम् आत्मतत्त्वं यदि न भासते तर्हि जगदान्त्यप्रसङ्गः अतः प्रतिबोधविदितम् इति न्यायेन सर्वस्यापि ज्ञानस्य ब्रह्मविषयकत्वस्य सत्त्वात् अहमज्ञः इति ज्ञानेपि साक्षी ब्रह्मैव भासते इति कृत्वा तस्यापि मोक्षकारणत्वं स्यात् अतः अज्ञानतत्कार्य अविषयकत्वमपि तत्र निवेशनीयं मोक्षकारणीभूतज्ञानस्य अज्ञानविषयकं न भवेत् अज्ञानकार्यविषयकमपि न भवेत् जातं समग्रं गृहीतं तथाविधम् आत्मविषयकज्ञानं मोक्षकारणमिति वक्तव्यम् इति तत्र अज्ञान तत्कार्य इत्यस्य अज्ञान तत्प्रयुक्ता इत्यर्थः
यतः अज्ञानं तत् कार्यं च विहाय अन्यदपि किञ्चिदस्ति अस्ति वा साक्षी अस्ति न न न न असत् मास्तु असतः पदार्थत्वमेव मास्तु अविद्याचित् सम्बन्धः अविद्याचित् सम्बन्धः षडस्माकमनादयः इत्यत्र अविद्याचित् सम्बन्धः इत्यस्ति खलु अविद्याचित् सम्बन्धः अनादिः स्वरूपेण अनादिः इति कृत्वा अज्ञानकार्यं न अज्ञानमपि न परन्तु अज्ञानप्रयुक्तं न कार्यम् अज्ञानकार्यत्वाभावेपि अज्ञानप्रयुक्तत्वं वर्तते किं नाम अज्ञानप्रयुक्तत्वम् अज्ञानाधीनस्थितिकत्वम् अज्ञानचैतन्यसम्बन्धस्य वर्तते अतः तस्यापि सङ्ग्रहाय अज्ञान तत्प्रयुक्त अविषयकम् आत्ममात्रविषयकं ज्ञानम् इति परिष्कर्तव्यम् ज्ञानाविषयकत्वम् उच्यते चेदेव तत् सम्बन्धविषयकत्वमपि आगतं न न अज्ञानमिति कश्चित् पदार्थः खलु अज्ञानतत्कार्य अविषयकत्वम् इत्युक्तं चेत् अज्ञान एवं आत्मसम्बन्धः नैव भासते अवश्यं सोऽपि सङ्गृहीतो भवति खलु न भवति अज्ञानम् इति अज्ञानज्ञानम् इत्युक्ते अज्ञानसम्बन्धोऽपि भासते इति नास्ति भासते वा अज्ञानज्ञाने सम्बन्धोऽपि भासते इति न अज्ञानं यदा न भासते तदा सम्बन्धः भासते इति वक्तुं न शक्यते न अहमज्ञः इति ज्ञाने अज्ञानसम्बन्धो भासते सत्यं परन्तु यद्यद् अज्ञानज्ञानं तत्र अज्ञानसम्बन्धो भासते इति नास्ति अज्ञानम् इति ज्ञानमपि अज्ञानज्ञानं भवति खलु इदानीं यदा अज्ञानविषयकं ज्ञानं नास्ति तदानीम् अज्ञानसम्बन्धः न भासते तर्हि अज्ञानाविषयकत्वम् इति उच्यते चेदेव अज्ञानसम्बन्धाविषयकत्वं न भवति यत् किं किं विषयो न भवेत् इति यदा उच्यते तदा पृथगेव दर्शनीयम् अज्ञानं विषयो न भवेत् मोक्षकारणीभूतज्ञानस्य अज्ञानं विषयो न भवेत् अज्ञानप्रयुक्तमपि विषयो न भवेत् इति अन्यथा अज्ञानप्रयुक्तस्यापि पृथक् सङ्ग्रहो न स्यात् नापेक्षितः स्यात् भवदुक्तरीत्या सर्वम् अज्ञानाधीनं खलु एवञ्च अज्ञानं विषयो न इत्येतावता कदाचित् पश्यतु अयं घटः इति ज्ञाने अज्ञानं विषयो वा न विषयः परन्तु घटस्तु वस्तुगत्या अज्ञानकार्यं परन्तु अज्ञानं विषयः नाम अज्ञानत्वेन विषयः इत्यर्थः अज्ञानत्वेन अज्ञानविषयकज्ञानम् इत्युक्ते तत् स्वतन्त्रं किञ्चित् ज्ञानं सम्भाव्यते अहं न जानामि इत्यत्र अज्ञानम् अज्ञानत्वेन विषयः परन्तु अज्ञानसम्बन्धोऽपि विषयः न जानामि इत्यत्र अज्ञानवान् अहम् इति मम अज्ञानस्य सम्बन्धो विषयः अन्यानि अज्ञानज्ञानानि भवन्ति खलु अज्ञानं ज्ञाननिवर्त्यम् इत्येकं ज्ञानम् अज्ञानं ज्ञाननिवर्त्यम् इदम् अज्ञानज्ञानमेव खलु इदम् अस्ति अज्ञानस्य तथा अज्ञानसम्बन्धस्य भानं नास्ति अज्ञानस्य अज्ञानत्वेन भानं विनापि अज्ञानकार्यस्य भानं वर्तते अस्ति तस्मादेव तत् पृथक् गृहीतम् इति वक्तुं शक्नुमः किन्तु अज्ञानं यथा तथा किन्तु अज्ञानसम्बन्धस्य तथा भानं नास्ति अज्ञानं विना भानं न भवति सम्बन्धः इति कृत्वा सम्बन्धिभानं विना न भासते सम्यक् तस्मात् किमर्थं वक्तव्यम् नाम प्रयुक्तत्वं तदर्थमेव उच्यते इति तदर्थं नोच्यते मया अज्ञानसम्बन्धो यदि भासते तर्हि अवश्यम् अज्ञानं भासते अङ्गीकुर्मः परन्तु अज्ञानं भासते इति कृत्वा अज्ञानसम्बन्धो भासते इति नास्ति तर्हि सङ्ग्रहः कर्तव्यः अज्ञानस्य पृथक् सङ्ग्रहाय मया उक्तम् अस्तु अनन्तरं पर्यालोचयामः इदानीम् अग्रे दूरं गच्छति तत् परिष्कारविचारः एवञ्च अज्ञान अविषयकज्ञानस्य मोक्षहेतुत्वम् इति तु अस्माकं रीत्या वर्तते तद्रीत्या तु नास्ति अचेतनप्रधानं खलु तया तत्स्थाने गृह्यते तस्मात् मोक्षकारणीभूतज्ञान अविषयीभूतः कश्चित् पदार्थः अत्र अव्यक्तशब्देन अवश्यं ग्राह्यः इति ज्ञायते कुतः श्रुतिः मुमुक्षोः कृते अग्रे गच्छति अव्यक्तम् इत्युक्त्वा न स्थापयति अव्यक्तात् पुरुषः परः इति अव्यक्तात् परस्य सर्वापेक्षया परस्यैव पदार्थस्य मोक्षकारणीभूतज्ञानविषयत्वं श्रुत्या उक्तं ततः पूर्वं विद्यमानस्य मोक्षकारणीभूतज्ञानविषयत्वं नास्ति इत्येवं यदा पर्यालोचयामः तर्हि साङ्ख्याभिमतम् अत्र अचेतनप्रधानं
न ग्रहणमर्हति इति ज्ञायते। न च अनुपदिष्टं पदार्थज्ञानं पुरुषार्थम् इति शक्यं प्रतिपत्तुं तस्मादपि न अव्यक्तशब्देन प्रधानम् अभिधीयते। अस्माकं तु रथरूपकक्लुप्त अत्र एकः रेफः गतः विन्द्यताम् शरीराद्यनुसरणेन विष्णोरेव परमं पदं दर्शयितुम् उपन्यासः इत्यनवद्यम्। अस्माकं रीत्या कथं वक्तव्यं? रथरूपकक्लुप्तशरीराद्यनुसारेण रथरूपके कल्पिताः ये शरीरादयः तत्क्रमेण परमपदं निचाय्य तत् मृत्युमुखात् प्रमुच्यते इत्यत्र निचाय्य तत् किं? निचाय्य तत् तदित्यनेन विष्णुपदं विष्णोः परमं पदम् इत्युक्ते निर्गुणं स्वरूपम् इत्यर्थः। तत् निचाय्य इत्युक्तम् अव्यक्तं निचाय्य इति नोक्तम्। एवञ्च अव्यक्तपदार्थस्य अत्र निचाय्यत्वं नाम ज्ञेयत्वम् उपास्यत्वं वा निश्चयविषयत्वं वा वक्तव्यं। तत्तु मोक्षकारणीभूतज्ञानविषयत्वेन रूपेण उपदेशः कस्य इति विचारणीयं। तद् विष्णोः परमं पदम् तस्यैव, ततः पूर्वतनपदार्थस्य नास्ति। एतदुपस्थापनाय अन्यत् सर्वम् उक्तम् इत्येव ज्ञायते। अतः भवदीयरीत्या अत्र व्याख्यानं न युज्यते इति। सांख्योपि पुरुषज्ञानमेव अपेक्षते। इदं प्रतियोगिविधेयः खलु अस्य प्रधानस्य प्रतियोगिविधेया एव, तथापि भेदज्ञानं मोक्षकारणमिति तेन स्वीकृतं खलु। तर्हि प्रतियोगिविधेया ज्ञेयत्वमपि मोक्षकारणीभूतज्ञानविषयत्वमेव भवति। प्रतियोगिविधेयापि ज्ञेयत्वमस्ति एव तस्य। इदं त्यक्त्वा तस्य तत् सम्यगेव। पर्यवसानं तत्र इत्युक्तेपि मोक्षकारणीभूतज्ञानस्य आकारः कः इति वक्तव्यं। पर्यवसानमित्यादि कथनेन प्रयोजनं नास्ति। मोक्षकारणीभूतज्ञानस्य आकारः कः? भेदज्ञान तत्र अहम् अचेतनप्रधानात् तद्विकाराश्च विलक्षणः इत्येव। अहं नाम पुरुषः, आत्मतत्त्वं विलक्षणम् इति इदमेव ज्ञानं। तदपेक्षया अन्यत् ज्ञानं तेन मोक्षाय नोपदिष्टं। ततः परं इदम् एतत् ज्ञात्वा ततः परं मोक्षाय किं कर्तव्यम् इत्युक्ते चित्तवृत्तिनिरोधः एव कर्तव्यः। एतत् ज्ञानं वैराग्यहेतुः, वैराग्यानन्तरं चित्तवृत्तिनिरोधः, चित्तवृत्तिनिरोधेन मोक्षः इति योगशास्त्रस्य साङ्ख्यशास्त्रस्य योजने एवमेव लभ्यते इति अनवद्यम्। ज्ञेयत्वावचनाच्च इति जातं। वदतीति चेत् न प्राज्ञो हि प्रकरणात्। वदतीति चेत् इति पूर्वं किमुक्तं? ज्ञेयत्व अवचनाच्च इत्युक्तं खलु। अचेतन अव्यक्तपदार्थस्य अत्र ज्ञेयत्वं नोच्यते इत्युक्तं। वदति खलु इति अग्रे ज्ञेयत्वं नोक्तम् इति भवता उच्यते, तथा न। ज्ञेयत्वं वदति, अव्यक्तपदार्थस्य मुमुक्षुणा ज्ञेयत्वं वदति श्रुतिः अग्रे। तस्मात् पूर्वोक्तो हेतुः स्वरूपासिद्धः इति पुनः शङ्का। वदति इति चेत् न इति खण्डनं कर्तव्यम्। अत्राह साङ्ख्यः ज्ञेयत्वावचनात् इत्यसिद्धं। कथम् असिद्धं? नाम स्वरूपासिद्धिरस्ति। कुतः कथं? श्रूयते हि उत्तरत्र अव्यक्तशब्दोदितस्य प्रधानस्य ज्ञेयत्ववचनम्। अव्यक्तशब्दोदितस्य पदार्थस्य तत् प्रधानं वा माया वा इति इदानीं सन्दिग्धं भवतु। अव्यक्तशब्दोदितस्य प्रधानस्य तदीयरीत्या प्रधानस्य ज्ञेयत्वम् अग्रे उक्तं। कुत्र उक्तम्? अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्च यत् अनाद्यनन्तं महतः परं ध्रुवं निचाय्य तन्मृत्युमुखात् प्रमुच्यते। अत्र अचेतनप्रधानस्य ज्ञेयत्वम् उक्तं वा? न न न पश्यतु, अशब्दमस्पर्शमरूपमव्ययम् एतत् सर्वम् अचेतनप्रधानस्य सङ्गच्छते खलु। अशब्दमस्पर्शमरूपमव्ययं तथा अरसं नित्यं नित्यं सङ्गच्छते नित्यत्वात्। विकारशून्यमिति मास्तु। कश्चित् विकारः अस्ति, कूटस्थनित्यत्वं प्रतीयते अव्ययशब्दात्, परन्तु किञ्चित् एवम् उपचारेण व्याख्यानं कर्तव्यं। नाम मूलोच्छेदो नास्ति, परिणामिनित्यत्वमस्ति। परिणामिनित्यत्वं
त्रिगुणात्मकं स्वरूपं परित्यज्य अन्यथा न भवति खलु त्रिगुणात्मकं स्वरूपं तस्य नियतं वर्तते इति कृत्वा अव्ययत्वं कथञ्चित् वक्तव्यम् अशब्दमस्पर्शमरूपम् अव्ययं तथा रसं नित्यमगन्धवच्चयत् अनाद्यनन्तम् अनादि अनन्तम् एतावता अचेतनप्रधानमेव इति निश्चेतुं शक्यते वा परन्तु शक्यते महतः परं महत्तत्वापेक्षया परत्वं कस्य सांख्यस्मृत्यनुसारेण महत्तत्वं नाम बुद्धिः तदपेक्षया परत्वम् अचेतनप्रधानस्य एव एवञ्च महतः परं महच्छब्देन महत्तत्वं स्वीक्रियतां तस्य माता का वर्तते प्रकृतिरेव महत्तत्वस्य माता तर्हि महतः परम् इति सङ्गच्छते महतः परत्वं महतः परत्वेन रूपेण अचेतनप्रधानमत्र उक्तम् उक्त्वा महतः परं ध्रुवं तं महतः परं पदार्थं निचाय्य मृत्युमुखात् प्रमुच्यते इति न मोक्षः उक्तः तर्हि मोक्षकारणीभूतज्ञानविषयत्वेन अचेतनप्रधानम् उक्तं किल इति अत्र हि स्वपक्षभङ्गः एव आगतः स्वपक्षभङ्गो नाम इत्युक्ते वेदज्ञानं कारणं तत् प्रधानं न इति कृत्वा अन्ते तु सः पुरुषज्ञानमेव अपेक्षते इति तेन नोक्तं भो अस्माभिः कल्पनार्थं यत्नं कृतः तावदेव तेन अचेतनप्रधानज्ञानम् अपेक्षते इत्येव तस्य मतं मोक्षकारणीभूतज्ञानविषयत्वम् अचेतनप्रधानस्य अस्ति तद् श्रुत्या तथा उक्तं वा उक्तम् इति वदति इदानीं तावदेव इयमपि श्रुतिः किञ्चित् किं सङ्कोचमाश्रित्यैव योजनीया यतोहि अभिव्यक्तशब्दरहितम् इत्येव वक्तव्यं किम् अनभिव्यक्तशब्दादयः तत्र प्रधाने सन्ति एव खलु सूक्ष्मरूपेण तदस्तु सन्ति एव तदेव प्रधानं तदाकारेण परिणमते ग्राह्यत्वेन न सन्ति इति वक्तव्यं। तदेव अभिव्यक्तरूपेण तदेव सत्यं तदस्तु सत्यं तथैव परन्तु कथञ्चित् योजनं सम्भवति अत्र हि यादृशं शब्दादिहीनं प्रधानं महतः परं स्मृतौ निरूपितं तादृशमेव निचाय्यत्वेन निर्दिष्टं तस्मात् प्रधानमेव इदं नाम अव्यक्तशब्देन उच्यमानं प्रधानमेव तदेव च अव्यक्तशब्दनिर्दिष्टमिति इदं महतः परम् इति शब्देन एव इदम् इत्यनेन तस्मात् प्रधानमेव इदम् इत्युक्ते महतः परम् इति अस्मिन् वाक्ये उक्तम् अनाद्यनन्तं महतः परं किं तद् अचेतनप्रधानमेव तदेव तत्र अव्यक्तशब्देन उक्तम् एवं भाष्यार्थः तदेव च अव्यक्तशब्दनिर्दिष्टम् इति अत्र ब्रूमः महतः परम् अव्यक्तम् इत्येव अस्ति महतः परम् अव्यक्तम् इत्यस्ति अत्रापि महतः परं प्रतिविज्ञा भवति खलु महतः परम् इत्युक्त्वा तस्य निचाय्यत्वं च वदति तर्हि महतः परं यद्वस्तु तस्य निचाय्यत्वम् उक्तं खलु प्रश्नः समीचीनः अस्ति तदेव च अव्यक्तशब्दनिर्दिष्टमिति अत्र ब्रूमः नेहप्रधानम् इदानीं नेहप्रधानं निचाय्यत्वेन निर्दिष्टं प्राज्ञो हि इह परमात्मा निचाय्यत्वेन निर्दिष्टः इति गम्यते कुतः प्रकरणात् इदानीं किं क्रियते सिद्धान्तिना इत्युक्ते महाप्रकरणमादाय समाधानं दीयते इदञ्च प्रकरणम् परन्तु अयं प्रश्नः सम्यक् वर्तते तस्य खण्डनाय अन्या गतिर्नास्ति प्रकरण अननुरूपमिदं भवदीयम् अचेतनप्रधानं तत्र कृत्स्नां कठोपनिषदं पर्यालोचयामः तर्हि अचेतनप्रधानस्य अत्र कोऽपि व्यवहारः नास्त्येव इति न च नेहप्रधानं निचाय्यत्वेन निर्दिष्टं प्राज्ञो हि इह परमात्मा निचाय्यत्वेन निर्दिष्टः इति गम्यते इति इत्युक्ते महतः परं ध्रुवम् इत्यनेन प्राज्ञः परमात्मा एव अत्र ग्राह्यः तं निचाय्य तं ज्ञात्वा मृत्युमुखात् प्रमुच्यते इत्येव अर्थो वक्तव्यः अस्माकं रीत्या व्याख्याने क्लेशो नास्ति अशब्दमस्पर्शमरूपम् अव्ययम् इति तु पृष्टस्य प्रश्नस्य उत्तरं भवति अन्यत्र धर्मात् अन्यत्राधर्मात् यत्तत् पश्यसि तद्वद तस्य उत्तरम् अशब्दमस्पर्शमरूपम् अव्ययं निर्गुणं परमात्मतत्त्वम् उच्यते इति वक्तव्यं तस्य महतः परं ध्रुवम् इत्यनेन महतः परम् इत्यत्र हैरण्यगर्भी बुद्धिः इत्यादिकं वक्तुं शक्यते महतः परं भवति
ध्रुवं निचाय्यतं मृत्युमुखात् प्रमुच्यते इति प्राज्ञो हि इह परमात्मा निचाय्यत्वेन निर्दिष्टः इति गम्यते कुतः प्रकरणात् प्राज्ञस्य हि इदं प्रकरणं विततं वर्तते विततं व्याप्तं पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः इत्यादि निर्देशात् एष सर्वेषु भूतेषु गूढोत्मा न प्रकाशते इति दुर्ज्ञानत्ववचनेन तस्यैव ज्ञेयत्व आकाङ्क्षणात् पश्यन्तु एष सर्वेषु भूतेषु गूढः आत्मा एषः इति पुरुषशब्देन उक्तः पदार्थः एष सर्वेषु भूतेषु गूढः आत्मा न प्रकाशते नाम संसारदशायां स्वरूपेण न प्रकाशते यादृशप्रकाशः मोक्षाय अपेक्षते तथा न प्रकाशते नैव प्रकाशते इत्युक्ते स्वप्रकाशत्वभङ्गः स्यात् यथा मोक्षकारणीभूतं ज्ञानं यथा तद्विषयकं ज्ञानं भवेत् केवलेन रूपेण न भासते अध्यस्तरूपविशिष्टतया एव भासते अतः न प्रकाशते इति दुर्ज्ञानस्य दुर्ज्ञानत्वम् अत्र उक्तं दुर्ज्ञानत्वं परमात्मनो लिङ्गं दुर्ज्ञानत्वं नाम दुर्ज्ञेयत्वं परमात्मनो लिङ्गम् इति वचनेन तस्यैव ज्ञेयत्वाकाङ्क्षणात् यच्छेद् वाङ् मनसि प्राज्ञः इति च तज्ज्ञानस्यैव वागादिसंयमस्य विहितत्वात् यच्छेद् वाङ् मनसि प्राज्ञः इत्यादि योगः उपदिष्टः खलु निरोधः नियमनं यमनियमादिकम् उक्तम् एतत् सर्वं तज्ज्ञानायैव वागादिसंयमस्य इह विवक्षितत्वात् विहितत्वात् आत्मा न प्रकाशते इत्युक्तौ एवं सः उक्तः नाम मोक्षाय यथा प्रकाशते तथा न प्रकाशते सत्यं मोक्षाय प्रधानभिन्नत्वेन प्रकाशः अपेक्षते तस्य तथा न प्रकाशते इति योजयितुं शक्यते परन्तु अचेतनप्रधानस्य दुर्ज्ञेयत्वं नास्ति उपनिषत्सु दुर्ज्ञेयत्वम् इति उक्तिः असंसार्य आत्मतत्त्वस्यैव लिङ्गं दुर्ज्ञेयत्वं नाम उपनिषदैकवेद्यत्वम् इति अभिप्रायेण उच्यते दुर्ज्ञेयत्वमिति उपनिषदैकवेद्यत्वम् अचेतनप्रधानस्य तेनापि न स्वीक्रियते अनुमानगम्यत्वात् अनुमानगम्यं खलु तत् अचेतनप्रधानस्य स्वरूपम् अनुमानगम्यं वर्तते तस्मात् उपनिषदैकगम्यत्वाभिप्रायेण दुर्ज्ञेयत्वं तत्र व्याख्यातुं न शक्यते अस्माकं रीत्या तु आत्मना एव दुर्ज्ञेयत्वमिति तत् आत्मनः लिङ्गं भवति आत्मनः इत्युक्ते असंसार्य आत्मतत्त्वस्य लिङ्गं भवति प्रकरणं नास्ति इत्येव तदग्रेपि उच्यते तदेव यच्छेद् वाङ् मनसि प्राज्ञः इति च तज्ज्ञानायैव वागादिसंयमस्य विहितत्वात् मृत्युमुखप्रमोक्षणफलत्वाच्च यज्ञात्वा मृत्युमुखात् प्रमुच्यते इदमपि उपनिषत्सु प्रायेण उपनिषत्सु इत्येव उपनिषत्सु आत्मतत्त्वस्य लिङ्गम् इति ज्ञायते न हि प्रधानमात्रं निचाय्य मृत्युमुखात् प्रमुच्यते इति साङ्ख्यैरिष्यते साङ्ख्यमतेपि प्रधानं ज्ञातव्यं परन्तु प्रधानमात्रं ज्ञात्वा अत्र किं स्वारस्यं नाम तं निचाय्य मृत्युमुखात् प्रमुच्यते इति अवधारणं वर्तते तं निचाय्य इति यदा उच्यते तदा अवधारणं प्रतीयते खलु असतिबाधके अवधारणं भवति सर्वत्र तं निचाय्य तमेव निचाय्य इत्यस्ति तमेव विदित्वा इति अन्यत्र यथा उच्यते तद्वत् तं निचाय्य इत्यस्ति तर्हि तन्मात्रज्ञानं मोक्षकारणम् इति लभ्यते तर्हि तन्मात्रज्ञानं मोक्षकारणमिति यदि योजनीयं तर्हि अवश्यम् अचेतनप्रधानं ग्रहीतुं त्वयापि न शक्यते किमर्थम् अचेतनप्रधानमात्रज्ञानं मोक्षकारणमिति तव मतं नास्ति मोक्षाय अचेतनप्रधानस्य ज्ञातव्यत्वेपि अचेतनप्रधानमात्रज्ञानेन मोक्षो भवति इति भवता उच्यते वा नोच्यते मद्रीत्या चेत् अत्र परमात्मा अत्र महतः परम् इत्यनेन उक्तः तन्मात्रज्ञानस्य मोक्षकारणत्वं मद्रीत्या अस्ति अतः तम् इत्यस्य प्रतीयमानम् अवधारणं सावधारणमेव यथा विधेयगततया यदा प्रतीयते तदा अवश्यं सावधारणत्वं प्रतीयते एव तस्मात् तदपि त्वया उपपादयितुं न शक्यते न हि प्रधानमात्रं निचाय्य मृत्युमुखात् प्रमुच्यते इति साङ्ख्यैरिष्यते चेतनात्मविज्ञानादिः मृत्युमुखात् प्रमुच्यते इति तेषाम् अभ्युपगमः
चेतनस्य आत्मनः विज्ञानात् तद् अचेतनात् पृथक् ज्ञानात् इति तेषाम् अभ्युपगमः। तेषु सर्वेषु वेदान्तेषु प्राज्ञस्यैव आत्मनः धर्मत्वम् अभिलप्यते। तदपि उपनिषत्सु सर्वत्र अशब्दत्वं निर्गुणत्वेन प्रतिपादनं कस्य वर्तते? आत्मना तस्यैव, न तु अन्यस्य। तस्मात् न प्रधानस्य अत्र ज्ञेयत्वम् अव्यक्तशब्दनिर्दिष्टत्वं वा ज्ञेयत्वं वा नास्ति। एतावतापि अधिकरणं न समाप्तम्। इतः परं विस्तरेण कठोपनिषत् सन्दर्भस्य प्रकरणस्य निरूपणं। कठोपनिषदि कृत्स्नं कठोपनिषत् सन्दर्भम् अत्र आनीय अस्याम् उपनिषदि किं पृष्टं, किम् उत्तरितं, किं निरूपणीयमस्ति, एवं रीत्या समग्रं सन्दर्भं विचारयति। एवञ्च किं भवति, अधिकरणेषु किञ्चित् वाक्यमादाय यद्यपि विचारः आरभ्यते तथापि कयाचित् रीत्या केनचित् व्याजेन उपनिषत्सन्दर्भाः सर्वे विचारार्थम् आनीयन्ते एव। सूत्रभाष्ये कृत्स्नाकठोपनिषत् इदानीं कथं कीदृशस्य तत्त्वस्य उपस्थापनं करोति इति त्रयाणामेव चैवम् उपन्यासः प्रश्नश्च इति। अत्र प्रश्नः अपि अचेतनप्रधानविषयको नास्ति, उत्तरमपि अचेतनप्रधानविषयकं नास्ति इति विस्तरेण निरूप्यते। चेतनप्रधाननिराकरणम् इष्टमेव अस्ति।